ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्यै बीजरूपे नमोस्तुते। तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर, यादृशोऽसि महादेव तादृशाय नमो नमः। ध्वनि श्रूयते? सर्वप्रथमम् अस्याः व्याख्यानमालायाः केन्द्रबिन्दून् छात्रहितैषिणः उदारमनसः पदवाक्यप्रमाणज्ञान अस्माकं समेषां पूज्यान् सम्पूर्णानंद संस्कृत विश्वविद्यालयस्य अध्यक्षचरान् संप्राप्त सायुज्यान् प्रोफेसर राम मनोहर मिश्र गुरुचरणान् स्मारं स्मारं प्रणिपत्य अस्य अनुष्ठानस्य ये अध्यक्षाः भवन्ति अस्माकं समेषां पूज्याः गुरवः काशी हिंदू विश्वविद्यालये व्याकरणपदे तत्र प्रोफेसर पदे विद्यमानाः इदानीम् अध्यक्षपदम् अलङ्कुर्वन्तः अस्माकं गुरवः तान् अहं प्रणौमि। गुरुणादिष्टोऽहम् अत्र किञ्चित् विषयम् अधिकृत्य स्वकीयं व्याख्यानं प्रस्तौमि। तस्मिन्नेव क्रमे अस्य फेसबुक पटलस्य ये संचालकाः वर्तन्ते अस्माकं सुहृदः संस्कृताय समर्पित जीवनाः राजकुमार महाभागाः तेभ्यः अपि धन्यवादं प्रददामि। अत्र फेसबुक पटले अस्माकं द्वितीयं व्याख्यानं वर्तते। प्रथमं व्याख्यानम् अस्य फेसबुक पटलस्य उद्घाटनक्रमे अभूत्। सर्वप्रथमं व्याख्यानम् अत्र अस्माभिः प्रदत्तमिति सौभाग्यम् अस्माभिः प्राप्तं। द्वितीयं सौभाग्यम् अत्र वर्तते। अद्य वर्तते अत्र कार्यक्रमे समुपस्थितान् सर्वान् विदुषः यथायोग्यम् अभिवादनं सम्पाद्य अत्र इदानीम् उपस्थिताः वर्तन्ते अस्माकं पूज्याः गुरवः भोपाल परिसरे आचार्यपदम् अलङ्कुर्वाणाः प्रोफेसर प्रदीप पाण्डेय महाभागाः तान् अपि प्रणौमि। अन्यान् अपि अत्र श्रोत्रीन् यथा योग्यम् अभिवाद्य स्वकीयं व्याख्यानम् इदानीं प्रस्तौमि। मान्याः
अस्याः व्याख्यानमालायाः विषयः वर्तते कास्याः शास्त्रार्थपरम्परा भूतिपदार्थविमर्शः। विषयस्य चयनं कथम अभूत, कैः विषयः चितः इति न जाने, परन्तु अनुमिनोमि यत् अस्य विषयस्य चयनम् एतदर्थम् अभूत् यतो हि रुचीनां वैचित्र्यात् ऋजुकुटिलनानापथजुषाम् इति एका अभियुक्तिः वर्तते, शिष्टोक्तिः वर्तते। तया शिष्टोक्त्या जानीमः यत् समेषां जनानां भिन्ना भिन्ना रुचिः भवति। कश्चन जनः आम्लं विशेष रुचितया विशेष मनसा खादति, कश्चन मधुरं खादति, परन्तु यः मधुरं खादति सः विशेष रुचितया मधुरं खादति, अन्यानि अपि वस्तूनि खादति, तत्र नास्ति सन्देहः। तथैव अस्माकं शिव सायुज्य संप्राप्ताः गुरवः प्रोफेसर राम मिश्र मनोहर महाभागाः सर्वं व्याकरणशास्त्रं पाठयन्ति स्म। सर्वत्र तेषाम् अभिहतगतिः आसीत्, अत्र नास्ति सन्देहः। तथापि विशेषरुचिकरः विषयः गुरुचरणानां भूति तिलकम् इति टीका समन्वितः परिभाषेन्दुशेखरः आसीत् इति सर्वप्रसिद्धिः वर्तते। तदर्थम् एव अत्र तेषां पुण्यस्मृतौ व्याख्यानमालायाम् एतादृशः विषयः स्यात् इति अनुमिनोमि। अस्तु, अग्रे चलामः। मान्याः, परिभाषा द्विविधा भवति। पाणिन्युच्चरिता परिभाषा, मुन्यभिप्रेता परिभाषा च। पाणिन्युच्चरिता परिभाषा तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्य इत्याद्यः वर्तन्ते। मुन्यभिप्रेता परिभाषा त्रिविधा, लौकिकन्यायसिद्धा, तत्र वचनसिद्धा, ज्ञापकसिद्धा च। अत्र परिभाषेन्दुशेखरे मुन्यभिप्रेतानां परिभाषाणाम् एव संग्रहः वर्तते इति भूतिटीकाकृद्भिः प्रतिपादितम्। तत्र भूतिटीकाकाराः अत्र स्थितानां परिभाषाणां लक्षणं सम्पाद्य तत्र वदन्ति यत् अत्र परिभाषायाः किं लक्षणं, तदा संकेतग्राहकभिन्नत्वे सति शब्दधर्मिकसाधुत्वप्रकारक शास्त्रजन्य अप्रामाण्यज्ञानानास्कन्दितबोधसहकारित्वेन मुन्यभिप्रेतत्वे सति पाणिन्युच्चरितभिन्नत्वं परिभाषात्वम् इति टीकाकाराः, भूतिटीकाकाराः, आचार्याः, तात्याशास्त्रिणः वदन्ति। अतएव अत्र मुन्यभिप्रेतानां परिभाषाणां व्याख्यानं संग्रहस्य वर्तते। तत्रापि परिभाषेन्दुशेखरे त्रिविधः विभागः आचार्यैः कृतः। तत्र प्रथमः यः विभागः वर्तते
तत्रैव एका अन्यतमा परिभाषा भवति नानुबन्धकृतम् असारूप्यम्। मान्यः अस्याः परिभाषायाः विषये चर्चां कुर्मः। ततः पूर्वं वासरूपो स्त्रियाम् इति अस्यां परिभाषायाम् अवतरणरूपेण यत् सूत्रं समागतं वर्तते तत् सूत्रं पश्यामः। यतोहि अस्याः परिभाषायाः अवतरणे आचार्याः वदन्ति नन्वेवमपि वासरूपसूत्रेण कविषये अणोपि आपत्तिः अत आह नानुबन्धकृतम् असारूप्यम्। मान्याः वासरूप स्त्रियाम् इति एकं सूत्रं भवति। तत् सूत्रं त्रिपदात्मकं भवति। वा इति अव्ययपदम्, असरूपः इति प्रथमान्तम्, अस्त्रियां सप्तम्यन्तं पदम्। अत्र असरूपः इति अपवादि इत्यस्य विशेषणं भवति। तत्रापि असरूपः अर्थात समानं रूपं यस्य सः स्वरूपः, समानं रूपं यस्य तत्स्वरूपं सः स्वरूपः, अथ च न स्वरूपः इति असरूपः। समानं रूपं यस्य सः स्वरूपः, न स्वरूपः इति असरूपः। असरूपः अपवाद प्रत्ययः। यतोहि उत्सर्गापवाद भावं यत् प्रायः अस्मिन् शास्त्रे, व्याकरणशास्त्रे अपवादभूतेन शास्त्रेण उत्सर्गभूतस्य शास्त्रस्य बाधो भवति, नित्यमेव बाधो भवति। परन्तु तत्र इदं सूत्रं विकल्पेन विधानं करोति। इदं सूत्रं कथयति विकल्पेन असरूपः अपवाद प्रत्ययः उत्सर्गस्य बाधकः भवति स्त्री विषयं परित्यज्य, अर्थात स्त्री प्रत्ययं परित्यज्य। अस्य सूत्रस्य उदाहरणं किं भवति? तदा अस्य सूत्रस्य उदाहरणं भवति क्षिप्ता, क्षेप्ता, अथ च क्षेपकः, क्षिप्तः इति अस्य सूत्रस्य उदाहरणं भवति। कथमिति चेत् पश्यामः। अत्र क्षिप धातुः वर्तते। ततः इगुपधज्ञा प्रीकिरः कः इत्यनेन शास्त्रेण क प्रत्ययस्य प्राप्तिः वर्तते। अथ च अणबुल त्रिचौ इत्यनेन शास्त्रेण अणबुल त्रिच इत्यनयोः प्रत्ययोः प्राप्तिः वर्तते। अत्र अणबुल त्रिचौ इति शास्त्रम् उत्सर्गशास्त्रं वर्तते। अथ च इगुपधज्ञा प्रीकिरः कः इति शास्त्रम् अपवादभूतं शास्त्रं वर्तते। उत्सर्गभूतत्वं नाम अर्थात उत्सर्गशास्त्रत्वं कुत्र भवति? तदा व्यापकधर्मावच्छिन्नत्वं यत्र वर्तते, व्यापकधर्मावच्छिन्नं यत् शास्त्रं वर्तते तत् उत्सर्गशास्त्रं, व्याप्यधर्मावच्छिन्नं यत् शास्त्रं वर्तते तत् अपवादशास्त्रम्। तो अत्र अणबुल त्रिचौ इति शास्त्रं धातुमात्रम् आदाय अणबुल
त्रिच प्रत्ययोः विधानं करोति। इगुपधज्ञा प्रीकिरः कः इति शास्त्रं यत्र इक उपधायां भवेत् अन्यथा ज्ञा इत्यादयः ये धातवः तत्र पठिताः वर्तन्ते ते धातवः भवन्तु चेत् तत्र क प्रत्ययः भवति। अतएव व्यापकधर्मावच्छिन्नं यत् शास्त्रं वर्तते धातुत्वावच्छिन्नं शास्त्रं, धातुत्वम् अधिकृत्य यत् शास्त्रं प्रवर्तते अणबुल त्रिचौ इति शास्त्रं, तत्शास्त्रं सामान्य उत्सर्गशास्त्रं वर्तते। अथ च युगपदज्ञा प्रीकिरः कः व्याप्यधर्मावच्छिन्नं यत् शास्त्रं वर्तते तत् अपवादभूतं शास्त्रं वर्तते। इदानीं यदि वासरूपो स्त्रियामिति सूत्रं न स्यात् चेत् अपवादभूतेन युगपदज्ञा प्रीकिरः कः इत्यनेन शास्त्रेण नित्यमेव णबुल त्रिचौ इत्यस्य शास्त्रस्य बाधो भविष्यति। यदि बाधो भविष्यति चेत् क्षिप्तः इत्यस्य प्रयोगस्य सिद्धिः तु भविष्यति, परन्तु क्षिप्तः अथवा विक्षिप्तः, परन्तु विक्षेप्ता अथवा विक्षेपकः इत्यनयोः उदाहरणयोः सिद्धिर्न भविष्यति। तत्र क्षिप्तः इत्यस्य उदाहरणस्य केवलं सिद्धिर्भविष्यति, यतो हि अपवादभूतं यत् शास्त्रं वर्तते युगपदज्ञा प्रीकिरः कः तेनैव शास्त्रेण केवलं तत्र क प्रत्ययः भविष्यति। अथ च णबुल त्रिचौ इति शास्त्रं प्रबाध्य भविष्यति। अतएव क्षिप्तः इत्यस्यैव प्रयोगस्य सिद्धिः भविष्यति। क्षेपकः क्षेप्ता वा इत्यस्य प्रयोगस्य सिद्धिर्नैव भवितुम् अर्हति। अतएव तत्र इष्यते च विक्षिप्तः विक्षेप्ता विक्षेपकः इति त्रीणि रूपाणि इष्यते। अतएव अत्र वासरूपो स्त्रियामिति सूत्रं प्रवर्तते। तत्सूत्रं कथयति असरूपः अपवादप्रत्ययः उत्सर्गस्य विकल्पेन बाधको भवति चेत् यः अपवादभूतः प्रत्ययः वर्तते क युगपदज्ञा प्रीकिरः कः इत्यनेन शास्त्रेण विधीयमानः क प्रत्ययः सः प्रत्ययः विकल्पेन बाधको भविष्यति, यतो हि असरूपः वर्तते। अस्य तत्र प्रयोगावस्थायाम् अस्य प्रत्ययस्य स्वरूपम् अकारः भवति। तत्र त्रि इति स्वरूपं भवति, अथवा अक बु इत्यस्य अक इति स्वरूपं भवति। तत्स्वरूपभिन्नत्वात् असरूपः अपवादप्रत्ययः वर्तते क प्रत्ययः, अतएव उत्सर्गस्य विकल्पेन बाधकं भवति, विकल्पेन बाधको भवति। अनेन प्रकारेण त्रीणि रूपाणि त्रीणि उदाहरणानि अत्र सिद्ध्यन्ति। स्त्री विषये नैव प्रवर्तते, तो स्त्री विषये नैव प्रवर्तते। तेन चिकीर्षा इत्यत्र यद्यपि असरूप अपवाद प्रत्ययः क्तिन् प्रत्ययः वर्तते, तथापि तत्र तु नित्यमेव बाधो भवति। अतएव चिकीर्षा इत्यत्र अक्तिन् प्रत्ययः नैव जायते इति वासरूपस्त्रियाम् इत्यस्य शास्त्रस्य विवेचनं वर्तते। इदानीं नानुबन्धकृतम् असारूप्यमिति परिभाषायां गच्छामः। तत्र नानुबन्धकृतम् असारूप्यम् इतः पूर्वम् एका परिभाषा वर्तते, एकान्ताः अनुबन्धाः। अनुबन्धाः एकान्ताः भवन्ति। एकान्ताः अर्थात् अवयवाः। तो अनुबन्धाः अवयवाः भवन्ति। यदि अनुबन्धानाम् अवयवत्वम् अङ्गीक्रियते चेत् तत्र युगपदज्ञा प्रीकिरः कः अथवा अयं प्रत्ययः क प्रत्ययः
कर्मण्यनित्यनेन जायमानः अण् प्रत्ययः इति उभयोः प्रत्ययोः विरूपत्वं भविष्यति, यतोहि अनुबन्धाः अवयवाः भवन्ति। तो यदि अवयवः भविष्यति चेत् अण् इत्यत्र या आनुपूर्वी वर्तते सा आनुपूर्वी क इत्यत्र नास्ति, अतएव विरूपः असरूपः अपवादप्रत्ययः वर्तते। एतदर्थं तत्र क इत्यस्य बाधकः अण् इति विकल्पेन क इत्यस्य बाधकः अण् विकल्पेन भविष्यति चेत् गोदः गोदायः इत्यादि तत्र प्रयोगद्वयस्य सिद्धिः संभविष्यति। अतएव अत्र उच्यते नानुबन्धकृतम् असारूप्यम्, अर्थात अनुबन्धकृतं सारूप्यं नैव भवति। यदि अस्याः परिभाषायाः संचारो भविष्यति चेत् पूर्वम् अनुबन्धानां निवृत्तिः भविष्यति। तो यदि अनुबन्धानां निवृत्तिः भविष्यति चेत् क प्रत्यय इगुपधज्ञाप्रीकिरः कः इत्यनेन शास्त्रेण विधीयमानः यः क प्रत्ययः वर्तते तत्र अनुबन्धः ककारः वर्तते, तस्य विनिर्मुक्तिः भविष्यति। अथ च अण् कर्मण्यण् इत्यनेन शास्त्रेण विधीयमानः यः अण् प्रत्ययः वर्तते तत्रापि णकारस्य णकारः अनुबन्धः वर्तते, अतएव णकारस्य निवृत्तिः भविष्यति, तत्र अवशिष्टः अकारः भविष्यति, उभयत्र अकारः अवशिष्टः भविष्यति। एतदर्थं स्वरूपत्वम् आगमिष्यति। स्वरूपत्वात् तत्र विकल्पेन बाधो नैव भविष्यति, अपितु नित्यमेव बाधो भविष्यति। अनेन प्रकारेण गोदः इत्यस्यैव प्रयोगस्य सिद्धिर्भविष्यति, न तु गोदायः इत्यस्य प्रयोगस्य सिद्धिः भविष्यति। पूर्वं तु एतत् तु अवतरणं वर्तते, नन्वेवमपि वासरूपसूत्रेण क विषये अणोपि आपत्तिः, अत आह नानुबन्धकृतम् असारूप्यम्। अनेन प्रकारेण अवतरणस्य संगतिः तत्र क्रियते। मूले अवतरणस्य संगतिः अनेन प्रकारेण क्रियते। तदनन्तरम् अस्माभिः उक्तमेव यत् त्रिविधा परिभाषा वर्तते, ज्ञापकसिद्धालोकन्यायसिद्धा वाचनिकी। अत्र इयं परिभाषा ज्ञापकसिद्धा परिभाषा वर्तते। तो ज्ञापकसिद्धा परिभाषा वर्तते चेत् केन शास्त्रेण ज्ञापिता इयं परिभाषा इति जिज्ञासा जायते। तदा ददाति दधात्युर्विभाषा इति एकं शास्त्रं वर्तते, अनेन शास्त्रेण इयं परिभाषा ज्ञापिता वर्तते। तत्र ददाति दधात्युर्विभाषा इति शास्त्रं स्वप्रत्ययं विदधाति, स्वप्रत्ययस्य विधानं करोति। तेन ददः दधः इत्यनयोः प्रयोगयोः सिद्धिर्भवति। अत्र स्याव्यधाश्रुसंस्रवतीर्णवसावह्रीलिहश्लिषस्वसश्च, स्याव्यधाश्रुसंस्रवतीर्णवसावह्रीलिहश्लिषस्वसश्च इति शास्त्रं वर्तते। अनेन शास्त्रेण तत्र क प्रत्ययस्य प्राप्तिः वर्तते। अथ च ददाति दधात्युर्विभाषा इत्यनेन शास्त्रेण स्वप्रत्ययस्य प्राप्तिः वर्तते। यदि अनुबन्धकृतम् असारूप्यं नैव अङ्गीक्रियते, अनुबन्धकृतम् यदि अनुबन्धकृतम् असारूप्यम् अङ्गीक्रियते, सिद्धान्ततः अनुबन्धकृतम् असारूप्यं नैव भवति, परन्तु इदानीं
परिभाषा नानुबंधकृतम असारूप्यम इयं परिभाषा ज्ञापिता नास्ति ततः पूर्वम अनुबंधकृतम असारूप्यम तु भविष्यति एव। अतएव ददाति दधात्योर्विभाषा इत्यनेन शास्त्रेण विधीयमानः यः सप्रत्ययः वर्तते तस्य या आनुपूर्वी वर्तते सकारः तदुत्तरवर्ती अकारः अथ च स्याव्यधाश्रुसंस्रवतीर्णवसावह्रीलिहश्लिश स्वसश्च इत्यनेन शास्त्रेण विधीयमानः यः क प्रत्ययः वर्तते तत्र आनुपूर्वी ककारोत्तरवर्ती अकारः इति वर्तते। अतएव उभयत्र आनुपूर्वी भिन्ना वर्तते। यतो हि सारूप्यम नाम असारूप्यम इत्युक्ते सारूप्य भिन्नत्वम। सारूप्यम नाम स्वघटक यावद वर्ण घटितत्वम। तो स्वघटक यावद वर्ण घटितत्वम सारूप्यम अंगीक्रियते चेत स्वम स इति तदघटक वर्णाः सकारः तदुत्तरवर्ती अकारः तदघटितत्वं ककारे नास्ति। अतएव आनुपूर्वी भिन्ना भिन्ना वर्तते। भिन्ना भिन्ना आनुपूर्वी यदि वर्तते चेत विकल्पेन बाधो भविष्यति। तो विकल्पेन यदि बाधो भविष्यति चेत स्वयमेव विकल्पस्य अत्र लाभः संजातः। तदर्थं विभाषा इति शास्त्रं किमर्थम्? तदर्थं विभाषा इति पदं किमर्थं? ददाति दधात्युर्विभाषा इति शास्त्रे विभाषा इति पदं व्यर्थम। यतो हि आनुपूर्वी भिन्ना भिन्ना यदि वर्तते तदा वासरूपो स्त्रियाम् इत्यनेन शास्त्रेण स्वयमेव वैकल्पिक विधिः तत्र भविष्यति। एकदा सप्रत्ययः भविष्यति, द्वितीय क्रमे च क प्रत्यय स्याव्यधाश्रुसंस्रवतीर्णवसावह्रीलिह श्लीष स्वसश्च इत्यनेन शास्त्रेण तत्र क प्रत्ययः भविष्यति चेत विकल्प रूपस्य प्राप्ति वैकल्पिक रूपस्य प्राप्ति स्वयमेव भविष्यति। तदर्थं ददाति दधात्योर्विभाषा इत्यस्मिन् शास्त्रे विभाषा ग्रहणं व्यर्थम। तद विभाषा ग्रहणं व्यर्थीभूय ज्ञापयति यत् नानुबन्धकृतम् असारूप्यम्। अनुबंधकृतं सारूप्यम असारूप्यम नैव भवति। अर्थात अनुबंधः सारूप्यस्य विघातकः नैव भवति। तो अनुबंधः स्वरूपस्य विघातकः नैव भवति। अतएव अनुबंध विनिर्मुक्त पदार्थोपस्थित्यां तत्र सकार ददाति दधात्युर्विभाषा इत्यनेन शास्त्रेण जायमानः यः प्रत्ययः वर्तते स्वप्रत्ययः। अथ च स्याव्यधाश्रुसंस्रवतीर्णवसावह्रीलिः श्लीष स्वसश्च इत्यनेन शास्त्रेण विधीयमानः यः क प्रत्ययः वर्तते तत्र समानमेव अनुबंध विनिर्मुक्त पदार्थोपस्थित्यां समानमेव तत्र रूपम् आगमिष्यति। अतएव स्वरूपत्वात् अत्र विकल्पेन बाधो न भविष्यति। तदर्थं विभाषा ग्रहणं चरितार्थम। तो ज्ञापकं तदेव वरम यत् स्वांसे चरितार्थम वचन सिद्धि फलमन्यत्र। तो ज्ञापकम अभूत विभाषा इति पदम अत्र श्रेष्ठत्वं वरम श्रेष्ठ तत्र वरम श्रेष्ठः। तो श्रेष्ठत्वं कदा आगमिष्यति? तदा कथयति स्वांसे चरितार्थता भवेत्। तो स्वांसे चरितार्थता भवेत्। अतएव तत्र दधाति दधात्युर्विभाषा अथ च स्याव्यधाश्रुसंस्रवतीर्णवसावह्रीलिह श्लीष स्वसश्च इत्यत्रापि तत्र विकल्पस्य लाभः नैव भवितुमर्हति। तदर्थं विभाषा ग्रहणम् आवश्यकं। तो स्वांसे चरितार्थं वचन सिद्धि फलमन्यत्र गोदः इत्यस्य प्रयोगस्य सिद्धि भवति। गोदायः इत्यस्य प्रयोगस्य सिद्धिर्नैव भवति। तो इदं फलं भवति। अनेन प्रकारेण तत्र अस्याः परिभाषायाः मूले आचार्येण नागेशभट्टेन तत्र प्रतिपादितम्। अग्रे तदेव कथयति यत् ददाति दधात्युर्विभाषा इति सूत्रेण तत्र क विषये
तत्र नहीं सबाधकस्य कस्य वैकल्पिक विधानम अस्याः ज्ञापकम् कस्य तत्र स इत्यस्य अपवादभूतस्य कस्य वैकल्पिक विधानम अस्याः ज्ञापकम् इति तत्र परिभाषा विषये परिभाषेन्दुशेखरे मूले ददाति दधात्युर्विभाषा इति अणबाधकस्य तत्र अणप्रत्ययः तेन भवति स्याव्यधाश्रुसंस्रवतीर्ण वसावह्रीलिः श्लीष स्वसश्च इत्यनेन सप्रत्ययः भवति तत्र सप्रत्ययस्य स तदेव अणबाधकस्य सस्य विकल्पविधायकम् अस्याः ज्ञापकं तेन गोदः इत्यादौ नाडीति वा स्वरूपसूत्रे भाष्ये स्पष्टम्। तो अनेन प्रकारेण तत्र परिभाषायाः ज्ञापनं ददाति दधात्युर्विभाषा इत्यनेन शास्त्रेण अभूत् अस्य ज्ञापक विषये वा स्वरूपो स्त्रियाम् इत्यस्मिन् सूत्रे भगवता भाष्यकारेण उक्तम्। एतत् तत्र किम् अत्र व्याख्यानं मौलिकम् अर्थात् मूलस्य इदं व्याख्यानं वर्तते। इदानीं तत्र अस्मिन् विषये भूतिकाराः वदन्ति। तो भूतिकाराः सर्वप्रथमं तत्र अवतरणविषये वदन्ति, अवतरणविषये आक्षिपन्ति यत् इदम् अवतरणं नैव समीचीनं नन्वेवमपि वासरूपसूत्रेण क विषये अणोपि आपत्तिः अत आह नानुबन्धकृतम् असारूप्यम् इदम् अवतरणं यद्वर्तते तत् नैव समीचीनम् इति पूर्वपक्षरूपेण भूतिकाराः वदन्ति। कथमिति चेत् तत्र कथयन्ति द्विविधा अवस्था वर्तते, औपदेशिकावस्था प्रायोगिकावस्था च। तत्र औपदेशिकावस्थायां प्रत्यय विधानस्य किमपि फलं नास्ति। तो औपदेशिकावस्थायां प्रत्यय विधानस्य किमपि फलं नास्ति, अतएव तत्र प्रायोगिकावस्थायां तत्र एते प्रायोगिकावस्थायाम् एव प्रत्ययस्य यतो हि प्रयोगसिद्धिविषये एव प्रत्ययानां विधानं भवति। तो प्रयोगसिद्धिविषये यदि प्रत्ययानां विधानं भवति चेत् प्रत्ययानां सार्थक्यं प्रयोगविषये एव प्रयोगावस्थायामेव वर्तते। तो प्रायोगिकावस्थायामेव प्रत्ययानां तत्र प्रत्ययानां सार्थकता, औपदेशिकावस्थायां सार्थकता नास्ति। अथ च प्रयोगावस्थायां तत्र इगुपधज्ञा आतोनुपसर्गे कः, अथ च आतोनुपसर्गे कः इत्यनेन विधीयमानः यः क प्रत्ययः, अथ च तत्र गोदः इत्यत्र द्वयोः प्राप्तिः आतोनुपसर्गे कः इत्यनेन यः क प्रत्ययः वर्तते, अथ च कर्मण्यण् इत्यनेन यः अण् प्रत्ययः वर्तते तस्य अनुबन्धविनिर्मुक्त पदार्थोपस्थितिः इति नियमेन तत्र केवलम् आकारस्य उपस्थितिः भविष्यति। यदि आकारस्य उपस्थितिः भविष्यति चेत् तत्र स्वरूपत्वं वर्तते, असरूपत्वं नास्ति। तत्र स्वरूपत्वं वर्तते, असरूपत्वं नास्ति। अतएव असरूपाभावे वासरूपो स्त्रियाम् इत्यस्य शास्त्रस्य विषयः एव नास्ति। यदि अस्य शास्त्रस्य विषयः नास्ति चेत् विकल्पेन प्राप्तिरेव नास्ति। तदर्थं तत्र नानुबन्धकृतम् असारूप्य, तदर्थं तत्र अस्याः परिभाषायाः आवश्यकता नास्ति। अतएव अस्याः परिभाषायाः कथं ज्ञापकं भविष्यति इति तत्र भूतिकाराणां पूर्वपक्षः। तदा तत्र कथयति न हि प्रयोगावस्थायामपि तत्र दोषाः आपतन्ति। कुत्र? तत्र
कथयति हनश्च वधः मूर्तौ घनः। तो हनश्च वधः मूर्तौ घनः इत्यत्र वधः इत्यस्य वधेन दस्युम् इति तत्र उदाहरणं वर्तते। तो हनश्च वधः इत्यत्र वध हन धातुः वध आदेशः भवति, अपप्रत्ययश्च भवति। अथ च मूर्तौ घनः इति शास्त्रं वर्तते, तत्र हन धातुः हकारस्य घकारः भवति, अपप्रत्ययश्च भवति। उभयत्र अपप्रत्ययः वर्तते। इदानीम् अत्र सरूपत्वं वर्तते। तो अत्र असरूप, इदानीम् असरूपस्य कुत्रापि सार्थक्यं नास्ति। तो असरूपस्य यतोहि एकं स्थलं भवद्भिः प्रदर्शितं, तत् स्थलं वर्तते आतोनुपसर्गे कः इत्यनेन शास्त्रेण जायमानः क प्रत्ययः, अथ च कर्मण्यणि इत्यनेन जायमानः अण् प्रत्ययः। तो तत्र तु अनुबन्ध विनिर्मुक्त पदार्थोपस्थितिः यदि सिद्धान्तम् अङ्गीकुर्मः तदा तु तत्र अस्य शास्त्रस्य अत्र असरूपः नास्ति, स्वरूपः एव वर्तते। असरूपग्रहणस्य कुत्रापि सार्थक्यं नाभूत्। तो असरूपस्य कुत्रापि सार्थक्यं नास्ति, अतएव असरूपग्रहणं व्यर्थीभूय एव ज्ञापयति। प्रयोगावस्था एव अङ्गीकर्तव्या, न तु तत्र औपदेशिकावस्था। अनेन प्रकारेण तत्र भूतिकाराणाम् आशयः। तदा कथयति मूर्तौ घनः हनश्च वधः मूर्तौ घनः इत्यत्र एतादृशी स्थितिः वर्तते। तत्र हन धातोः प्रकृतिः हन इति वर्तते, तत्र वध आदेशः अपप्रत्ययश्च भवति। अथ च हन इत्यत्र हकारस्य घकारः भवति, अपप्रत्ययश्च भवति। इदानीम् अत्र अपप्रत्ययः उभयत्र वर्तते। वैकल्पिकेन बाधकः अत्र न स्यात्, एतदर्थम् असरूपग्रहणं सार्थकम्। यतोहि यदि अत्र किं वर्तते, यदि अत्र स्वरूपः वर्तते चेत् स्वरूपः वर्तते विकल्पेन बाधो भविष्यति। तो विकल्पेन स्वरूपः वर्तते विकल्पेन बाधो भविष्यति, तदर्थम् असरूपग्रहणं सार्थकम्। यदि असरूपग्रहणं क्रियते चेत् असरूप प्रत्ययानामेव वैकल्पिक बाधकं भविष्यति, स्वरूप प्रत्ययानां तु नित्यमेव बाधो भविष्यति। तो अनेन प्रकारेण अत्र सार्थक्यम् असरूपपदस्य वर्तते इति भूतिकाराः वदन्ति। तदा तत्र कथयन्ति यदि अत्र अपप्रत्ययः हनश्च वधः मूर्तौ घनः इत्यनेन इत्यनयोर्मध्ये वैकल्पिक यदि बाध्यबाधक भावो भविष्यति चेत् तत्र वध एकदा हन इत्यस्यापि वध आदेशः भविष्यति चेत् तत्र अभ्रवधः इत्यस्य प्रयोगस्य सिद्धिः भविष्यति। वस्तुतः अभ्रघनः इत्यस्य सिद्धिः भवति, अभ्रवधः इति प्रयोगः नैव भवति। तदा अत्र सार्थक्यम् असरूपपदस्य वर्तते इति भूतिकाराणाम् उत्तरं। पुनः तत्र आक्षिपति यदि एकमेव लक्ष्यं वर्तते हनश्च वधः मूर्तौ घनः, तदा अत्र न्यासः क्रियते, सूत्रान्तरं क्रियते। कीदृशं क्रियते, कथं क्रियते, तदा तत्र कथयति यत् हनश्च वधः अमूर्तौ इति प्रथमः न्यासः। हनश्च वधः अमूर्तौ, द्वितीयश्च मूर्तौ घनः। तदा तत्र मूर्तिभिन्ने एव हन आदेशः, हन इत्यस्य वध आदेशः भविष्यति चेत् अभ्रवधः इत्यस्य प्रयोगस्य सिद्धिः नैव भविष्यति। तो अनेन प्रकारेण एकस्य लक्ष्यस्य सिद्धिः यदि कर्तव्या वर्तते तदा तस्य लक्ष्यस्य सिद्धिः तु
न्यासान्तरं कृत्वा सूत्रान्तरं कृत्वा कर्तुं शक्यते। हनश्च वधः अमूर्तौ मूर्तौ घनः। अनेन प्रकारेण न्यासं कृत्वा अत्र वारणं कर्तुं शक्यते। असरूपपदस्य पुनः वैयर्थ्यं वर्तते। तत्र व्यर्थीभूय असरूपपदम् इदमेव ज्ञापनं करिष्यति यत् प्रायोगिकावस्थायामेव तत्र प्रायोगिकावस्थायामेव परिभाषायाः तत्र आवश्यकता वर्तते। पुनः अग्रे कथयति, नहि यदि अत्र मूर्तौ घनः तत्र हनश्च वधः अमूर्तौ मूर्तौ घनः इति न्यासं कृत्वा कदाचित् अत्र दोषस्य वारणं क्रियते, तथापि अन्यत्र दोषः वर्तते। कुत्र दोषः? तदा पुनः अग्रे तत्र लक्ष्यान्तरं वदति यत् तत्र इगुपधज्ञा प्रीकिरः कः आतोनुपसर्गे कः ब्रह्मज्ञः इत्यस्य प्रयोगस्य सिद्धिर्भवति। ब्रह्म जानाति ब्रह्मज्ञः। तत्र ब्रह्म जानाति ब्रह्मज्ञः इत्यत्र एकम् आतोनुपसर्गे कः इति शास्त्रम्। अनेन शास्त्रेण क प्रत्ययः भवति। अथ च इगुपधज्ञा प्रीकिरः कः इत्यनेन शास्त्रेण क प्रत्ययः भवति। अत्र क प्रत्ययः तत्रापि क प्रत्ययः अत्रापि क प्रत्ययः उभयत्र क प्रत्ययः वर्तते। स्वरूपः वर्तते। अतएव स्वरूपः वर्तते चेत् असरूपः वासरूपो स्त्रियाम् इत्यत्र यदि असरूपग्रहणं नैव भविष्यति चेत् स्वरूपः यः प्रत्ययः वर्तते तत्रापि वैकल्पिकबाधकत्वं भविष्यति। तदर्थम् असरूपग्रहणम् आवश्यकं। तदा कथयति अतएव अत्र वैकल्पिक अत्र स्वरूपः वर्तते तो स्वरूपेपि वैकल्पिकबाधकत्वं भविष्यति। बाधकत्वं भविष्यति चेत् ब्रह्मज्ञ इत्यत्र एकदा आतोनुपसर्गे कः इत्यनेन क प्रत्ययः भविष्यति। द्वितीयक्रमे विकल्पक्रमे तत्र इगुपधज्ञा प्रीकिरः कः इत्यनेन शास्त्रेण क प्रत्ययः भविष्यति। तदा किं भविष्यति? तेन दोषः कः? कथयति अत्र आतोनुपसर्गे कः इत्यनेन शास्त्रेण यदि क प्रत्ययस्य विधानं भवति ब्रह्मज्ञ इत्यस्य प्रयोगस्य सिद्धिर्भवति चेत् तत्र उपपदमतिं इत्यनेन नित्यसमासः भवति। अतएव ब्रह्मज्ञ इत्यस्यैव प्रयोगस्य केवलं सिद्धिर्भवति। यदि इगुपधज्ञा प्रीकिरः कः इत्यनेन शास्त्रेण क प्रत्ययस्यापि विधानं स्यात् इत्यनेनापि शास्त्रेण वैकल्पिक रूपेण क प्रत्ययस्य विधानं स्यात् चेत् किं भविष्यति चेत् एकदा ब्रह्मणः ज्ञ इत्यस्यापि प्रयोगस्य तत्र सिद्धिर्भविष्यति। यतोहि यदा इगुपधज्ञा प्रीकिरः कः इत्यनेन शास्त्रेण क प्रत्ययः भविष्यति तदा उपपदमतिं इत्यनेन शास्त्रेण नित्यसमासः उपपदमतिं इति नित्यसमासं करोति। अत्र उपपदत्वम् अधिकृत्य प्रत्ययस्य विधानं नास्ति। अतएव षष्ठीशास्त्रेण सामान्य तत्र षष्ठीशास्त्रेण षष्ठी इति शास्त्रेण षष्ठी समासो भविष्यति। सः समासः महाविभाषाधिकारे वर्तते। तो महाविभाषाधिकारे वर्तते अतएव एकदा समासः भविष्यति अन्यत्र समासाभावो भविष्यति। तो ब्रह्मणः ज्ञ अथ च ब्रह्मज्ञ इति तत्र प्रयोगद्वयस्य सिद्धिर्भविष्यति। तो अनेन प्रकारेण अत्र प्रयोगद्वयस्य सिद्धिः भविष्यति। अयमेव दोषः। तो अस्य दोषस्य वारणार्थम् अवश्यमेव तत्र किं कर्तव्यम्? असरूपग्रहणं कर्तव्यं। तो असरूपग्रहणस्य चारितार्थ्यम् अन्यत्रापि वर्तते। तो यदि तथैव अन्यत्रापि तुण्डपरिमृजः मूलविभुजः
तो तुंद परिमृजः मूल विभुज तुंद शोकयोः परिमृजापनुदोः अथ च मूल विभुजादिभ्यः कः इत्यत्र तुंद शोकयोः परिमृजापनुदोः इत्यनेन क प्रत्ययः अथ च तत्र आतोनुपसर्गे अथवा मूल विभुजादिभ्यः कः इत्यनेनापि क प्रत्ययः। तो अत्रापि किं भविष्यति, अत्रापि उपपद समासस्य आपत्तिः भविष्यति। एकदा आतोनुपसर्गे कः इत्यनेन क, एकदा अनेन तुन्दशोकयोः परिमृजापनुदोः इत्यादिना शास्त्रेण प्रत्ययः भविष्यति चेत् पुनः तादृशी एव आपत्तिः भविष्यति। अर्थात् उपपद समासस्य एकदा विधानं भविष्यति चेत् नित्य समासः अन्यत्र वैकल्पिक समासः अनेन प्रकारेण नैके दोषाः समापतन्ति तदर्थम् असरूपग्रहणं सार्थकम्। यदि असरूपग्रहणं सार्थकं चेत् व्यर्थं नास्ति, असरूपग्रहणं व्यर्थं नास्ति चेत् एतद् ज्ञापनं नैव कर्तुं शक्नोति यत् तत्र प्रायोगिकावस्थायामेव असरूपग्रहणं कर्तव्यम् इति नैव अंगीकर्तुं नैव ज्ञापयितुं नैव वक्तुं शक्नोति। यतोहि व्यर्थीभूय किमपि ज्ञापनं करोति अत्र व्यर्थत्वं नास्ति। तो अनेन प्रकारेण असरूपग्रहणस्य अन्यत्रापि फलं वर्तते, तत्फलं कुत्र वर्तते तदा तत्र ब्रह्मज्ञः तुन्दपरिमृजः इत्यादि प्रयोगाणामपि तथैव स्थितिः वर्तते। तत्रापि असरूपस्य तत्र वासरूपो स्त्रियाम् इत्यत्र असरूपग्रहणस्य फलं वर्तते। अतएव भूतिकाराः वदन्ति मम मते तु किं भविष्यति, तदा कथयति मम मते क प्रत्ययः, मम मते तु औपदेशिकावस्थायां यद् वर्तते तत्र यदि सारूप्यं वर्तते चेत् तत्र सारूप्यम् अधिकृत्य प्रवर्तनं भविष्यति, असारूप्यम् अधिकृत्य तत्र प्रवर्तनं नैव भविष्यति। तदर्थं परिभाषायाः आवश्यकता वर्तते। यतोहि औपदेशिकावस्थायां तत्र गोदः इत्यत्र आतोनुपसर्गे कः इत्यनेन क प्रत्ययस्य प्राप्तिः, कर्मण्यण् इत्यनेन शास्त्रेण अण् प्रत्ययस्य प्राप्तिः। तो तत्र अण् क इत्यनयोर्मध्ये भेदः वर्तते औपदेशिकावस्थायां। तो औपदेशिकावस्थायां भेदः वर्तते। तत्र क इत्यत्र ककारः तदुत्तरवर्ती अकारः वर्तते, अथ च अण् इत्यत्र अकारः तदुत्तरवर्ती णकारः वर्तते। उभयोः आनुपूर्वी भिन्ना वर्तते। अतएव आनुपूर्व्याः तत्र भेदत्वात् तत्र असरूपत्वं वर्तते। असरूपत्वात् तत्र वैकल्पिक बाधस्य प्राप्तिः वर्तते। तदर्थम् इयं परिभाषा आवश्यकी, नानुबन्धकृतम् असारूप्यम्। अनेन प्रकारेण तत्र अस्य अवतरणस्य सार्थक्यं सम्पादितं भूतिटीकाकृद्भिः आचार्यैः तत्र शास्त्रिभिः। अनेन प्रकारेण एतत् तो निष्कर्षरूपेण समागतं वर्तते यत् औपदेशिकावस्थायामेव असरूपत्वं गृह्यते। यदि औपदेशिकावस्थायाम् असरूपत्वं वर्तते चेत् तत्र असरूपत्वम् आदाय तादृशम् असरूपत्वम् आदाय वासरूपो स्त्रियाम् इत्यनेन शास्त्रेण प्राप्तिः भवति। तदर्थं नानुबन्धकृतम् असारूप्यम् इत्यस्याः परिभाषायाः आवश्यकता भवति। तो अवतरणं समीचीनम् औपदेशिकावस्थाम् अधिकृत्य। अनेन प्रकारेण इदम् एतद् व्याख्यानं कृतम्। अग्रे पुनः उच्यते, आचार्यैः उच्यते यत्
किम पूर्वं परिभाषायाः ज्ञापनम अभूत। तो परिभाषायाः ज्ञापनानन्तरं प्रायोगिक अवस्थायाः एव ग्रहणं स्यात्, औपदेशिकावस्थायाः ग्रहणं न स्यात्। प्रायोगिकावस्थायाः ग्रहणं भविष्यति, औपदेशिकावस्थायाः ग्रहणं नैव भविष्यति परिभाषा ज्ञापनानन्तरम्। यतो हि प्रयोगे एव प्रत्ययानां सार्थक्यं वर्तते इति भूतिकाराणां तत्र आशयः। तदा तत्र कथयति इदं समीचीनं नास्ति, केचित्तु वदन्ति इति, केचित्तु इति कृत्वा अत्र आक्षिपन्ति भूतिटीकाकाराः। तदनन्तरं ते ये प्रायोगिकावस्थायां तत्र प्रायोगिकावस्थायामेव अस्याः परिभाषायाः सार्थक्यम् इति ये वदन्ति तं प्रति पृच्छन्ति, अस्तु भोः, अत्र प्रायोगिकावस्था यदि गृह्यते चेत् किं तत्र प्रयोगावच्छेदेन सारूप्यं भवेत्, तदा वैकल्पिकबाधकत्वं तत्र नित्यमेव बाधो भविष्यति। अथवा प्रयोगावच्छेदेन यदि असरूपत्वं भवेत् तदा वैकल्पिकबाधकं भविष्यति। अथवा प्रयोगमात्रावच्छेदेन सारूप्यं भवेत् अथवा असारूप्यं भवेत् तदा परिभाषायाः प्रवृत्तिः भविष्यति। किं भविष्यति? तत्र प्रयोगावस्थायाः असारूप्यं, प्रयोगमात्रावच्छेदेन असारूप्यं, अथवा यत्किंचित् प्रयोगेन असारूप्यं, प्रयोग सामानाधिक, यत्किंचित् प्रयोग सामानाधिकरण्येन असारूप्यं भवेत्, अथवा प्रयोगमात्रावच्छेदेन असारूप्यं भवेत्। तो प्रथमः यत्, अर्थात् प्रथमः वर्तते यत् यत्किंचित् प्रयोगावच्छेदेन असारूप्यं भवेत्, अथवा प्रयोगावच्छेदेन सारूप्यं भवेत्। प्रथमः प्रयोगावच्छेदेन सारूप्यं गृह्यते चेत् तत्र मूलविभुजः इत्यत्र तुन्दशोकयोः तत्र मूलविभुजादिभ्यः कः इत्यनेन क प्रत्ययस्य प्राप्तिः वर्तते। आतोनुपसर्गे कः इत्यनेनापि तत्र क भविष्यति, यतो हि प्रयोगमात्रा यत्किंचित् प्रयोगेन तत्र किं वर्तते असारूप्यं, यत्किंचित् प्रयोगेन असारूप्यं वर्तते मूलविभुजः प्रथमा एकवचने, अथ च मूलविभुजाय इत्यत्र, तो इत्यत्र मूलविभुजाय इत्यत्र किं वर्तते चतुर्थैकवचने असारूप्यं वर्तते। तो असारूप्यत्वात् अत्र प्रयोगमात्रावच्छेदेन तत्र प्रयोगमात्रावच्छेदेन यदि प्रथमः प्रयोगमात्रावच्छेदेन यदि अङ्गीक्रियते चेत् मूलविभुजाय मूलविभुजः इत्यत्र सारूप्यं सर्वत्र नास्ति। तो सारूप्यं सर्वत्र नास्ति चेत् एकदा आतुनुपसर्गे कः इत्यनेन क प्रत्ययः भविष्यति, अन्यत्र च युगपथज्ञाप्रीकिरः कः इत्यनेन क प्रत्ययः भविष्यति चेत् असरूपः अत्र स्वरूपत्वं यद्वर्तते स्वरूपत्वं तत् कीदृशम् एतादृशं प्रायोगिक अवस्थायां सारूप्यं नैव अङ्गीकर्तुं शक्यते, यतो हि प्रयोगावच्छेदेन सादृश्यम् अत्र नास्ति। मूलविभुजः मूलविभुजाय इति उभयोः मध्ये असारूप्यं वर्तते, अतएव असारूप्यत्वात् अत्रापि वासरूपो स्त्रियाम् इत्यनेन शास्त्रेण वैकल्पिकबाधो भविष्यति। द्वितीयः प्रयोगमात्रावच्छेदेन सारूप्यं यदि नैव अङ्गीकर्तुं शक्यते यत्किंचित् प्रयोगावच्छेदेन तदा कथयति नान्त्यः,
अर्थात यत्किंचित प्रयोगावच्छेदेनापि नैव अंगीकर्तुं शक्यते। यत्किंचित सादृश्यम, तो यत्किंचित सादृश्यम प्रयोगावच्छेदेन सादृश्यम भवेत् चेत् स्तंभसकृतोरिन् इत्यनेन शास्त्रेण स्तंभकारः, तो स्तंभकारः इति प्रयोगः वर्तते, स्तंभकारः इत्यस्यापि प्रयोगस्य सिद्धिः भवति। तो तत्र किं वर्तते, स्तंभकारः स्तंभकारः, तो स्तंभकारः इत्यस्य प्रयोगस्य सिद्धिः स्तंभ उपपदपूर्वक क्री धातुः तत्र स्तंभकृतोरिन् इत्यनेन इनि प्रत्ययः भवति स्तंभकरी, पुनः आचार किवन्तः भवति, पुनः स्तंभकरय इति भवति, पुनः आचार्य किवन्तं कृत्वा यकाराकारयोः लोपं विधाय तत्र स्तंभकरः इति रूपं जायते। अथ च पुनः कर्मण्यण् इत्यनेन अण् भवति चेत् तत्र अण् कृते स्तंभकारः, तो अत्रापि यत् किंचित सादृश्यं तु वर्तते, तो यत् किंचित सादृश्यं वर्तते अतएव स्वरूपत्वं वर्तते, वैकल्पिक बाधकत्वं नैव भविष्यति। तो तदेव कथयति यदि नान्त्यः स्तंभ नान्त्यः प्रयोग सामानाधिकरण्येन सारूप्यग्रहणे कर्मण्यण् इति एतद्विहितस्य अण् प्रत्ययस्य स्तंभकृतोरिन् इति विकल्पेन बाधकं न स्यात्। यद्यपि तत्र विकल्पेन बाधः भवति परन्तु अत्र स्वरूपत्वं समागतं, यतो स्तंभकरः स्तंभकारः इत्यनयोर्मध्ये स्वरूपत्वं यत्किंचित् स्वरूपत्वं समागतं, तो यत्किंचित् स्वरूपत्वं समागतं अतएव स्वरूपत्वात् नित्यमेव बाधो भविष्यति, तदा स्तंभकरः स्तंभकरी इत्यस्यैव एकस्य प्रयोगस्य सिद्धिः भविष्यति, स्तंभकारः इत्यस्य प्रयोगस्य सिद्धिः भवितुं नार्हति। अनेन प्रकारेण तत् कथयति यत् प्रायोगिकावस्थायां सारूप्यग्रहणं कर्तव्यम् इति मतं नैव समीचीनतां भजते। प्रायोगिकावस्थायां यदि अंगीक्रियते सारूप्यम् अंगीक्रियते तदा नूनं तत्र प्रश्नः जायते यत् प्रयोगमात्रावच्छेदेन सादृश्यं भवेत्, यत् किंचित् प्रयोगसामानाधिकरण्येन सादृश्यं वा भवेत्। यदि प्रयोगमात्रावच्छेदेन सादृश्यम् अंगीक्रियते चेत् तत्र मूलविभुजाय इत्यत्र प्रयोगमात्रावच्छेदेन तत्र सादृश्यं नास्ति, तो प्रयोगमात्रावच्छेदेन सादृश्यं नास्ति, अतएव तत्र किं सादृश्यं यदि प्रयोगमात्रावच्छेदेन नास्ति चेत् कर्मण्यण् इति अण् इत्यपि भविष्यति। तो तदेव कर्मण्य तदेव कथयति तुंद बाध्यबाधक प्रसंग विकल्पेन बाधो, तत्रापि विकल्पेन बाध्यबाधक भावो भविष्यति। यतो हि असारूप्यम आगतं मूल विभुजः इत्यत्र प्रथमान्ते, अथ च मूल विभुजा इत्यत्र असारूप्यम आगतं वैकल्पिक बाध्यबाधः भावो भविष्यति। अनेन प्रकारेण भूतिकारेण अत्र व्याख्या तत्र सम्पादिता, यथामति अस्माभिः भवद्भिः तत्र भवतां पुरतः अस्माभिः व्याख्यानं समुपस्थापितं। तत्र भवन्तः शृण्वन्तः धन्यवादार्हाः सर्वान् पुनः तत्र अभिवाद्य अत्रैव विरमामि, नमामि च।